अष्टोत्तरशतसूर्यस्तोत्रम् धौम्य उवाच। सूर्योर्यमा भगत्वष्टा पूषार्कसवितारविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खंवायुश्च परायणम् सोमो बृहस्पतिः शुक्रो बुधो अंगारकः। इंद्रो विवस्ववान् दीप्तांशुः शुचिः शौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कंदो वै वरुणौ यमः। वैद्युतो जाठरश्चाग्निर्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः। कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तथा क्षणः। संवत्सरको अश्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मात्तमोऽनुदः। वरुणः सागरोऽसश्च जीमूतो जीवनोरिहा। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः। स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः। अनन्तः कपिलो भानुः कामदः सर्वतोमुखः। जयो विशालो वरदः सर्वधातु निषेचिता। मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः। धन्वन्तरिर्धूमकेतु रादिदेवोदिते सुतः। द्वादशात्मारविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम्। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः। नामाष्टशतकं चेदं प्रोक्तमेतत् स्वयंभुवा। सुरगणपितृयक्षसेवितं यसुरनिशाचरसिद्धिवन्दितं। वरकनकहुताशनप्रभं प्रणिपतितोऽस्मि हिताय भास्करं। सूर्योदये यः सुसमाहितः पठेत् स पुत्रदारान् धनरत्नसञ्चयान्। लभते जातिस्मरतां नरः सदा धृतिं च मेधा च स विन्दते पुमान्। इमं स्तवं देववर्ष्य यो नरः प्रकीर्तयेत् शुचिसुमनाः समाहितः। विमुच्यते शोकदवाग्निसागराल्लभेत् कामान् मनसा यथेप्सितान्। अष्टोत्तरशतसूर्यस्तोत्रम् धौम्य उवाच। सूर्योर्यमा भगत्वष्टा पूषार्कसवितारविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खंवायुश्च परायणम् सोमो बृहस्पतिः शुक्रो बुधो अंगारकः। इंद्रो विवस्ववान् दीप्तांशुः शुचिः शौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कंदो वै वरुणौ यमः। वैद्युतो जाठरश्चाग्निर्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः। कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तथा क्षणः। संवत्सरको अश्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मात्तमोऽनुदः। वरुणः सागरोऽसश्च जीमूतो जीवनोरिहा।
भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातु निषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धन्वन्तरिर्धूमकेतु रादिदेवोदिते सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः नामाष्टशतकं चेदं प्रोक्तमेतत् स्वयंभुवा सुरगणपितृयक्षसेवितं यसुरनिशाचरसिद्धिवन्दितं वरकनकहुताशनप्रभं प्रणिपतितोऽस्मि हिताय भास्करं सूर्योदये यः सुसमाहितः पठेत् स पुत्रदारान् धनरत्नसञ्चयान् लभते जातिस्मरतां नरः सदा धृतिं च मेधा च स विन्दते पुमान् इमं स्तवं देववर्ष्य यो नरः प्रकीर्तयेत् शुचिसुमनाः समाहितः विमुच्यते शोकदवाग्निसागराल्लभेत् कामान् मनसा यथेप्सितान् अष्टोत्तरशतसूर्यस्तोत्रम् धौम्य उवाच सूर्योर्यमा भगत्वष्टा पूषार्कसवितारविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खङ्वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधो अङ्गारकः इन्द्रो विवस्ववान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वै वरुणौ यमः वैद्युतो जाठरश्चाग्निर्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तथा क्षणः संवत्सरको अश्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोऽसश्च जीमूतो जीवनोरिहा भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातु निषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धन्वन्तरिर्धूमकेतु रादिदेवोदिते सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः नामाष्टशतकं चेदं प्रोक्तमेतत् स्वयंभुवा सुरगणपितृयक्षसेवितं यसुरनिशाचरसिद्धिवन्दितं वरकनकहुताशनप्रभं प्रणिपतितोऽस्मि हिताय भास्करं सूर्योदये यः सुसमाहितः पठेत् स पुत्रदारान् धनरत्नसञ्चयान्
लभते जाति स्मरतां नरः सदा धृतिं च मेधा च स विन्दते पुमान् इमं स्तवं देववर्ष्य यो नरः प्रकीर्तयेत् शुचिसुमनाः समाहितः विमुच्यते शोकदवाग्निसागराल्लभेत् कामान् मनसा यथेप्सितान्। अष्टोत्तरशतसूर्यस्तोत्रम् धौम्य उवाच सूर्योर्यमा भगत्वष्टा पूषार्कसवितारविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खंवायुश्च परायणम् सोमो बृहस्पतिः शुक्रो बुधो अंगारकः इन्द्रो विवस्ववान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वै वरुणौ यमः वैद्युतो जाठरश्चाग्निर्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तथा क्षणः संवत्सरको अश्वत्थः कालचक्रो विभावशुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोऽसश्च जीमूतो जीवनोरिहा भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातु निषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धन्वन्तरिर्धूमकेतु रादिदेवोदिते सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम् देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः नामाष्टशतकं चेदं प्रोक्तमेतत् स्वयंभुवा सुरगणपितृयक्षसेवितं यसुरनिशाचरसिद्धिवन्दितं वरकनकहुताशनप्रभं प्रणिपतितोऽस्मि हिताय भास्करं सूर्योदये यः सुसमाहितः पठेत् स पुत्रदारान् धनरत्नसञ्चयान् लभते जातिस्मरतां नरः सदा धृतिं च मेधा च स विन्दते पुमान् इमं स्तवं देववर्ष्य यो नरः प्रकीर्तयेत् शुचिसुमनाः समाहितः विमुच्यते शोकदवाग्निसागराल्लभेत् कामान् मनसा यथेप्सितान्। अष्टोत्तरशतसूर्यस्तोत्रम् धौम्य उवाच सूर्योर्यमा भगत्वष्टा पूषार्कसवितारविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खंवायुश्च परायणम् सोमो बृहस्पतिः शुक्रो बुधो अंगारकः इन्द्रो विवस्ववान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वै वरुणौ यमः वैद्युतो जाठरश्चाग्निर्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तथा क्षणः
संवत्सरको अश्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोऽसश्च जीमूतो जीवनोरिहा भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातु निषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धन्वन्तरिर्धूमकेतुरादिदेवोदिते सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम् देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः नामाष्टशतकं चेदं प्रोक्तमेतत् स्वयंभुवा सुरगणपितृयक्षसेवितं यसुरनिशाचरसिद्धिवन्दितं वरकनकहुताशनप्रभं प्रणिपतितोऽस्मि हिताय भास्करं सूर्योदये यः सुसमाहितः पठेत् स पुत्रदारान् धनरत्नसञ्चयान् लभते जातिस्मरतां नरः सदा धृतिं च मेधा च स विन्दते पुमान् इमं स्तवं देववर्ष्य यो नरः प्रकीर्तयेत् शुचिसुमनाः समाहितः विमुच्यते शोकदवाग्निसागराल्लभेत् कामान् मनसा यथेप्सितान्। अष्टोत्तरशतसूर्यस्तोत्रम् धौम्य उवाच सूर्योर्यमा भगत्वष्टा पूषार्कसवितारविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खंवायुश्च परायणम् सोमो बृहस्पतिः शुक्रो बुधो अंगारकः इन्द्रो विवस्ववान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वै वरुणौ यमः वैद्युतो जाठरश्चाग्निर्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तथा क्षणः संवत्सरको अश्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोऽसश्च जीमूतो जीवनोरिहा भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातु निषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धन्वन्तरिर्धूमकेतुरादिदेवोदिते सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम् देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः नामाष्टशतकं चेदं
प्रोक्तमेतत् स्वयंभुवा सुरगणपितृयक्षसेवितं यसुरनिशाचरसिद्धिवन्दितं वरकनकहुताशनप्रभं प्रणिपतितोऽस्मि हिताय भास्करं सूर्योदये यः सुसमाहितः पठेत् स पुत्रदारान् धनरत्नसञ्चयान् लभते जातिस्मरतां नरः सदा धृतिं च मेधा च स विन्दते पुमान् इमं स्तवं देववर्ष्य यो नरः प्रकीर्तयेत् शुचिसुमनाः समाहितः विमुच्यते शोकदवाग्निसागराल्लभेत् कामान् मनसा यथेप्सितान्।